नमः नमो भगित्तये भद्रावीन्यदा पनदासदा रुद्रावे नमो नित्ये गुर्जये धात्रये नमो नमः ज्योत्स्नावे चंद्ररूपिण्ये सुखावे सददं नमः कल्याणये पनदाविद्ये सिद्धये कुरुमो नमो नमः नैऋत्ये भूविद्यां लक्ष्मी सवान्नये नमो नमः दुर्गावे दुर्गोपारावे सारावे सर्वकारिण्ये खात्वये तथैव कृष्णावे दुम्रावे सददं नमः उदीसो माति रुद्रावे नदास्तस्यै नमो नमः नमो जगत्पतिष्ठावे देव्यै कीर्त्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायति सद्विदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चितो नित्य विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता मस्तस्यै नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु खान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता।